अथ 250तमोऽध्यायः। श्रीशुक उवाच इत्थं सोऽनुगृहीतोऽङ्गकृष्णेनेक्ष्वाकुनन्दनः तं परिक्रम्य सन्नम्य निश्चक्राम गुहामुखात् सवीक्ष्य क्षुल्लकान् मर्त्यान् पशून् वीरुद्वनस्पतीन् मत्वा कलियुगं प्राप्तं जगाम दिशमुत्तरां। तपः श्रद्धायुतो धीरो निस्सङ्गो मुक्तसंशयः समाधाय मनः कृष्णे प्राविशद्गन्धमादनं बदर्याश्रममासाद्य नरनारायणालयं सर्वद्वन्द्वसहः शान्तः तपसाराधयद्धरिं भगवान् पुनराव्रज्य पुरीं यवनवेष्टितां हत्वा म्लेच्छबलं निन्ये तदीयं द्वारकां धनं नीयमाने धने गोभिर्नृभिश्चाच्युतचोदितैः आजगाम जरासन्धस्त्रयो विंशत्यनीकपः विलोक्य वेगरभसं रिपुसैन्यस्य माधवौ मनुष्यचेष्टामापन्नौ राजन् दुद्रुवतुर्द्रुतं विहाय वित्तं प्रचुरमभीतौ भीरुभीतवत् पद्भ्यां पद्मपलाशाभ्यां चेरतुर्बहुयोजनं पलायमानौ तौ दृष्ट्वा मागधः प्रहसन् बली अन्वधावद्रथानीकैरीशयोरप्रमाणवित् प्रद्रुत्य दूरं संश्रान्तौ तुङ्गमारुहतां गिरिं प्रवर्षणाख्यं भगवान् नित्यदा यत्र वर्षति गिरौ निलीना वाग्नाय नाधिगम्य पदं नृप ददाह गिरिमेधोभिः समन्तादग्निमुत्सृजन् तत उत्पत्य तरसा दह्यमानतटादुभौ दशैकयोजनोत्तुङ्गान् निपेततुरधो भुवि अलक्ष्यमाणौ रिपुणा सानुगेन यदुत्तमौ स्वपुरं पुनरायातौ समुद्रपरिखां नृप सोऽपि दग्धा वितिमृषा मन्वानो बलकेशवौ बलमाकृष्य सुमहन् मगधान्मागधो ययौ आनर्ताधिपतिः श्रीमान् रैवतो रेवतीं सुतां ब्रह्मणा चोदितः प्रादाद् बलायेति पुरोदितं भगवानपि गोविन्द उपयेमे कुरुद्वः वैदर्भीं भीष्मकसुतां श्रियो मात्रां स्वयंवरे प्रमथ्य तरसाराग्नः शाल्वादींश्चैद्यपक्षगान् पश्यतां सर्वलोकानां तार्क्ष्यपुत्रः सुधामिव। राजोवाच भगवान् भीष्मकसुतां रुक्मिणीं रुचिराननां राक्षसेन विधानेन उपयेम इति श्रुतं भगवन् श्रोतुमिच्छामि कृष्णस्यामि ततेजसः यथा मागधशाल्वादीन् जित्वा कन्यामुपाहरत् ब्रह्मन् कृष्णकथाः पुण्या माध्विर्लोकमलापहाः को नु तृप्येत शृण्वानः श्रुतग्नो नित्यनूतनाः। श्रीशुक उवाच राजासीद् भीष्मको नाम विदर्भाधिपतिर्महान् तस्य पञ्चाभवन् पुत्राः कन्यैका च वरानना रुक्म्यग्रजो रुक्मरथो रुक्मबाहुरनन्तरः रुक्मकेशो रुक्ममाली रुक्मिण्येषां स्वसा सती सोपश्रुत्य मुकुन्दस्य रूपवीर्यगुणश्रियः गृहागतैर्गीयमानास्तं मेने सदृशं पतिं तां बुद्धिलक्षणौदार्यरूपशीलगुणाश्रयां कृष्णश्च सदृशीं भार्यां समुद्वोढुं मनोदधे बन्धूनामिच्छतां दातुं कृष्णाय भगिनीं नृप ततो निवार्य कृष्णद्विड् रुक्मी चैद्यममन्यत तदवेत्यासितापाङ्गी वैदर्भी दुर्मना भृशं विचिन्त्याप्तं द्विजं कञ्चित् कृष्णाय प्राहिणोद्धृतं द्वारकां समभ्येत्य प्रतिहारैः प्रवेशितः अपश्यदाद्यं पुरुषमासीनं काञ्चनासने दृष्ट्वा ब्रह्मण्यदेवस्तमवरुह्य निजासनात् उपवेश्यार्हयाञ्चक्रे यथात्मानं दिवौकसः तं भुक्तवन्तं विश्रान्तमुपगम्य सतां गतिः पाणिनाभिमृशन् पादावव्यग्रस्तमपृच्छत कच्चिद्विजवरश्रेष्ठ धर्मस्ते वृद्धसम्मतः वर्तते नातिकृच्छ्रेण सन्तुष्टमनसः सदा सन्तुष्टो यर्हि वर्तेत ब्राह्मणो येन केनचित् अहीयमानः स्वाद्धर्मात् स ह्यस्याखिलकामधुक् असन्तुष्टो सकृल्लोकानाप्नोत्यपि सुरेश्वरः अकिञ्चनोऽपि सन्तुष्टः शेते सर्वाङ्गविज्वरः विप्रान् स्वलाभसन्तुष्टान् साधून् भूतसुहृत्तमान् निरहङ्कारिणः शान्तान् नमस्ये शिरसा सकृत् कच्चिद्वः कुशलं ब्रह्मन् राजतो यस्य हि प्रजाः सुखं वसन्ति विषये पाल्यमानाः समे प्रियः यतस्त्वमागतो दुर्गं निस्तीर्येह यदिच्छया सर्वं नो ब्रूह्य गुह्यं चेत् किं कार्यं करवामते। एवं सम्पृष्टसम्प्रश्नो ब्राह्मणः परमेष्ठिना लीलागृहीतदेहेन तस्मै सर्वमवर्णयत्। रुक्मिण्युवाच श्रुत्वा गुणान् भुवनसुन्दर शृण्वतां ते निर्विश्य कर्णविवरैर्हरतोऽङ्गतापम्
रूपं दृशां दृशिमतामखिलार्थलाभं त्वय्यच्युता विशति चित्तमपत्रपं मे का त्वा मुकुन्द महती कुलशीलरूप विद्यावयो द्रविणधामभिरात्मतुल्यं धीरापतिं कुलवती न वृणीत कन्या काले नृसिंह नरलोकमनोभिरामम् तन्मे भवान् खलु वृतः पतिरङ्गजायामात्मार्पितश्च भवतोऽत्र विभो विधेहि मा वीरभागमभिमर्शतु चैद्य आराद् गोमा युवन् मृगपतिर्बलिमम्बुजाक्ष पूर्तेष्टदत्तनियमव्रतदेव विप्र गुरुवरचनादिभिरलं भगवान् परेशः आराधितो यदि गदाग्रज एत्यपाणिं गृह्णातु मेन दमघोषसुतादयोऽन्ये शोभाविनी त्वमजितोद्वहने विदर्भान् गुप्तः समेत्य पृतनापतिभिः परीतः निर्मथ्य चैद्यमगधेन्द्रबलं प्रसह्य मां राक्षसेन विधिनोद्वह वीर्यशुल्काम् अन्तःपुरान्तरचरीमनिहत्य बन्धुंस्त्वामुद्वहे कथमिति प्रवदाम्योपायम् पूर्वेद्युरस्ति महती कुलदेवी यात्रा यस्यां बहिर्नववधुर्गिरिजामुपेयात् यस्याङ्घ्रिपङ्कजरजः स्नपनं महान्तो वाञ्छन्त्युमापतिरिवात्मतमोपहत्यै यर्ह्यम्बुजाक्ष न लभेय भवत्प्रसादं जह्यामसून्व्रतकृशाञ्छतजन्मभिः स्यात् ब्राह्मण उवाच इत्येते गुह्यसन्देशा यदुदेव मया हृताः विमृश्य कर्तुं यच्चात्र क्रियतां तदनन्तरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिण्युद्वाह प्रस्तावे 52तमोऽध्यायः।